ग्लाव च्रें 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 ओम श्रीं रेम रेम क्लीं ग्लौ गम गणपतये नमः वर वरद सर्वजनं मे वजमानय स्वाहा ओम अयम रेम श्रीं श्री मोक्ष नमः शिव शक्ति कृपिन्यं ओम नामा शिवय ओम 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 श्री गुरुभ्यो नमः विदल्ल वेणु गोपालो स्तोत्रेय नमः ओम श्री कृष्णाय नमो नमः नारायणोय सप्तश्लोकी भगवत गीता ॐ इके गाचरं

रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणमनुषादिता रमणत्समरम् अनुषाधितारम् मणोरणीयां समनुस्मरे जहम् अर्वस्य दाता रमजिजरूपा आदित्यवर्णं तमसप्रदास्तात् ऊर्ध्वमूलमदशाकमश्रद्धं प्राहुरव्ययं चन्दांसि यस्य वर्णानि यस्त्वं वेद स हर्वस्य चाहं सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरगमेव वेद्यो वेदान्तकृत्वेदविदेव चाहं मन्मना भवमद्भक्तो मद्याजीमों नमस्पुरो मामेवैष्यति युक्तैवमात्मानं मत्परायणः इति श्रीमद्भगवद्गीतासुपनिषत्तु ब्रह्मविद्यायां योगशास्त्रे श्री अर्जुन कृष्ण श्रीकृष्णर्जुन संवाद सप्तलोक भगवद्गीतापूर्ण ओं श्रीकृष्णाय नम ओा नम ओं श्रीकृष्णाय नम ओं श्री कृष्णाय नम श्री कृष्णाश्रयस्त्रोत्र ూ నష్ట కాలేజ కలిధర్మీ పాషండ ప్రచురేకే కృష్ణే గతిర్మమాగే నష్టు కాళే కలిధర్మీ పాషండ ప్రచురే కృష్ణే గతిర్మమా स्वेच्छाक्रांतेषु देशेषु पापैकनलयेषु च सत्पीडा व्यग्रलोकेषु कृष्ण एव गतिर्मम गङ्गादितीर्थवर्येषु दुष्टैरेवावृतेष्वहिवृतेष्विहा तिरोहितादिदेदैवेषु कृष्ण एव अहङ्कारविमूढेषु सत्सुपपानुवर्तिषु लाभपूजार्धयज्ञेषु कृष्ण एव गतिर्मम अपरज्ञाननष्टेषु मन्त्रेषु व्रतयोगिषु तिरोहितार्धदैवेषु कृष्ण एव गतिर्मम नानावादविनष्टेषु सर्वकर्मव्रतादिषु पाषंडक प्रयत्न कृष्ण गतिम अजामिलाजिदोषाण नाशको नुभवेस्थित ज्ञापिता किल महात्मा कृष्ण गतिम प्राकृत सकला देवा गणितानंदक बृहस् पूर्णानंदो हरिस्तस्मा कृष्ण गतिम

इति श्रीवल्लभोऽ ब्रवीत् इति श्रीमद्वल्लभाचार्यविरचितम् श्रीकृष्णा श्रेयस्तोत्रं सम्पूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता शुचिनो भवन्तु लोका समस्ता सुखिनो भवन्तु शान्ति शान्तिः शान्तिः स्वस्ति